यजमानस्य संकल्पिता अमृतमृत्युञ्जय हवनाख्यं कर्म करिष्ये। ओं हौं यूं सः ओं भूर्भुवस्सुवः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् इमं यजमानं मदिनेकगोत्रोद्भवस्य शिवकिरण्नामधेयस्य यजमानस्य धर्मपत्न्याः माधवीनाम्न्याः सहकुटुम्बानाम् आयुष्याभिवृद्ध्यर्थं यजमानस्य सहकुटुम्बस्य मृत्योः पालय पालय रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयं नाशय नाशय दीर्घायुष्मन्तं कुरु कुरु दीर्घायुष्मतीं कुरु कुरु यजमानस्य पतिः सकलदेह आयुरारोग्यवन्तं कुरु कुरु यजमानस्य पतिः सकल नखशिखपर्यन्तं सकल व्याधिनिवृत्तिं कुरु कुरु यजमानस्य धर्मपत्न्याः दीर्घतो मङ्गल्याभिवृद्धिं कुरु कुरु। सहजों हौं ओं रुकमिव बन्धनान् मृत्योर्मुखे यमामृतात् स्वाहा। अमृतमृत्युञ्जयाय तन्नाम यजमानस्य अमृतमृत्युञ्जय देवता सम्पूर्णानुग्रहप्रसादसिद्धिरस्तु। तथास्तु।